दशरथकृत श्री शनैश्चरस्तोत्र नमः कृष्णाय नीलाय शिखि खण्ड निभायच नमो नीलमधूकाय नीलोत्फला निभायच नमो निर्मांसदेहाय दीर्घ श्रुति जठायच नमो विशाल नेत्राय शुष्कोदरभयानक नमः पौरुषगात्राय नमो नित्यं क्षुदार्ताय नमः नमो दीर्घाय शुष्काय कालदंष्ट्रनमोऽस्तु ते नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमस्ते सर्वभक्षाय वलीमुखनमोऽस्तु सूर्यपुत्र अथो दृष्टे नमस्तेस्तु नमोस्तुते नमो मन्दगते तुभ्यं निष्प्रभाय नमः तपसा ज्ञानदेहाय नित्ययोगरताय च ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे तुष्टो राज्यं तं क्रकुद्धो हारसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरो रगाः इति दशरथकृतश्रीशनैश्चरस्तोत्र सम्पूर्णम्